अथ 270तमः सर्गः। अतिकायम् हतम् श्रुत्वा लक्ष्मणेन महात्मना उद्वेगमगमद्राजा वचनम् चेदमब्रवीत्। धूम्राक्षः परमामर्षि सर्वशस्त्रभृताम् वरः अकम्पनः प्रहस्तश्च कुम्भकर्णस्तथैव च एते महाबला वीरा राक्षसा युद्धकाङ्क्षिणः जेतारः परसैन्यानाम् परैर्नित्यापराजिताः ससैन्यास्ते हता वीरा रामेणाक्लिष्टकर्मणा राक्षसाः सुमहाकाया नानाशस्त्रविशारदाः अन्ये च बहवः शूरा महात्मानो निपातिताः प्रख्यातबलवीर्येण पुत्रेणेन्द्रजिता मम तौ भ्रातरौ तदा बद्धौ घोरैर्दत्तवरैः शरैः यन्न शक्यम् सुरैः सर्वैरसुरैर्वा महाबलैः मोक्तुम् तद्बन्धनम् घोरम् यक्षगन्धर्वपन्नगैः तन्न जाने प्रभावैर्वा मायया मोहनेन वा शरबन्धाद्विमुक्तौ तौ भ्रातरौ रामलक्ष्मणौ ये योधा निर्गताः शूरा राक्षसा मम शासनात् ते सर्वे निहता युद्धे वानरैः सुमहाबलैः तम् न पश्याम्यहम् युद्धे योद्य रामम् स लक्ष्मणम् नाशयेत् सबलम् वीरम् स सुग्रीवम् विभीषणम् अहो सुबलवान् रामो महदस्त्रबलम् च वै यस्य विक्रममासाद्य राक्षसा निधनम् गताः तम् मन्ये राघवम् वीरम् नारायणमनामयम् तद्भयाद्धिपुरी लङ्कापि हि तद्वारतोरणा अप्रमत्तैश्च सर्वत्र गुल्मे रक्ष्या पुरी त्वियम् अशोकवनिका चैव यत्र सीताभिरक्ष्यते निष्क्रमो वा प्रवेशो वा ज्ञातव्यः सर्वदैव नः यत्र यत्र भवेद्गुल्मस्तत्र तत्र पुनः पुनः सर्वतश्चापि तिष्ठध्वम् स्वैः स्वैः परिवृता बलैः द्रष्टव्यम् च पदम् तेषाम् वानराणाम् निशाचराः प्रदोषे वार्धरात्रे वा प्रत्यूषे वापि सर्वशः नावज्ञा तत्र कर्तव्या वानरेषु कदाचन द्विषताम् बलमुद्युक्तमापतत् किम् स्थितम् यथा ततस्ते राक्षसाः सर्वे श्रुत्वा लङ्काधिपस्य तत् वचनम् सर्वमातिष्ठन् यथावत्तु महाबलाः तान् सर्वान् हि समादिश्य रावणो राक्षसाधिपः मन्युशल्यम् वहन् दीनः प्रविवेश स्वमालयम् ततः स सन्दीपितकोपवह्निर्निशाचराणामधिपो महाबलः तदेव पुत्रव्यसनम् विचिन्तयन् मुहुर्मुहुश्चैव तदा विनिश्वसन् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 270तमः सर्गः।